ॐ नाभ्या आसीदन्तरिक्षगोशीर्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात्तथा लोकाम् अकल्पयन्। चतुरस्रमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् प्रोक्षयेत। धेनुमुदरां प्रदर्शयेत। ऋतन्त्वा सत्येन बर्हिञ्जामि नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। शेषोपचारार्थे प्रार्थनापूर्वकं नमस्कारं करोमि। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।